सप्तमाध्यायः विज्ञानयोगः। श्रीभगवानुवाचः मयि असक्तमनः पार्थ योगं युञ्जन्मदाश्रया असंशया समग्रं मां यथा ज्ञायसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि अशेषतः यज्ज्ञात्वा नेह भूयो अन्यज्ज्ञात्वयम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतते सिद्धये यथा ताम् अपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरयम् इतस्तवन्यां प्रकृतिं विधि मे परां जीवभूतमहाबाहो ययेदं धार्यते जगत्। एतद्योनिनि भूतानि सर्वाणीति उपधारया अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मतः परं तरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशि सूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथ्व्यां च तेजश्चास्मि विभास्वसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमताम् अस्मि तेजस्तेजस्विनामहम्। बलं बलवत्त्वं चाहं कामरागविवर्जितं धर्मविरुद्धयो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावः राजसस्तामसः च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणैर्भावैरिभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। देवी हि एषा गुणमयी मम माया दुरत्यया माम एव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढः प्रपद्यन्ते नराधमाः मायया आपरतो ज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्थो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽर्थी अर्थम् अहं स च मम प्रियः। उदारः सर्वः एवेते ज्ञानी तव आत्मा एव मे मतम् आस्थितः स हि युक्तात्मा माम् एवानुत्तमां गतिम्।
बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्येते। वासुदेव सर्वमिति स महात्मा सुदुर्लभः। कामस्तैस्तैर्हिते ज्ञानः प्रपदयन्ते अन्यदेवतः। तं तं नियमम् आस्थया प्रकृत्या नियतः स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्या तस्य चलां श्रद्धां ताम् एव विदधाम्यहम्। स तया श्रद्धया युक्ता तस्याराधनामिहते लभते च तथा कामा मया एव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवति अल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धया परं भावम् अजानन्तो ममाव्ययम् अनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको माम् अजम् अव्ययम्। वेदहं समिति तानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां तव अन्तर्गतं पापं जाननं पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रतः। जरामरणमोक्षया मामाश्रिता यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम्। साधिभूतादिदेवे मां साध्ययज्ञ च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तचेतसः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विज्ञानयोगो नाम सप्तमोऽध्यायः। अष्टमोऽध्यायः तारकब्रह्मयोगः। अर्जुनोवाच किं तद्ब्रह्म किम् अध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किम् उच्यते। अधियज्ञः कथं कोऽत्र देहेऽस्मि मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽस्मि नित्यात्मभिः। श्रीभगवानुवाच अक्षरं परमं ब्रह्म स्वभावोऽध्यात्मनुच्यते भूतभावोद्भवकारो विसर्गः कर्म संज्ञितः। अधिभूतं शरोभावः
पुरुषश्चाधिदेवतम् अधियज्ञो अहम् एवात्र देहे देहाभृतांवर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् या प्रयाति स मद्भावम् याति नास्ति यत्र संशयः यं यं वापि स्मरन् भावम् त्यज्यते अन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युद्धय च मयि अर्पता मनोबुद्धि माम् एव यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणानामनुशासितारम् अन्योरन्येऽंशनम् अनुस्मृत्य सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसा परस्तुता प्रयाणकाले मनस अचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमवयस्य सम्यक् सातं परं पुरुषमुपैति दिव्यम् यदक्षरं वेद वेदो वदन्ति विषयन्ति यद्यत्तयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण पर्यवेक्षये सर्वद्वाराणि संयम्य मनोहृदि निरुद्धय च मूर्धानि अध्यात्मनः पराणम् आस्थितो योगधारणम् ओमिति एकाक्षरं ब्रह्म व्याहारमाम् अनुस्मरान् या प्रयाति त्यजन्तेऽहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मनः संसिद्धिं परमां गतः आब्रह्मभुवनान् लोकः पुनरवतीर्णो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते अहोरात्रविदो जनाः अव्यक्ताद्व्यक्त्याः सर्वः प्रभवन्ते अहरागमे रात्रे आगमे प्रलीयन्ते तत्र अव्यव्यक्तसंख्यके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रे आगमे अवशः पार्थ प्रभवते आहरागमे परतस्मातु भावयोऽन्यो अव्यक्तो अव्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तो अक्षरो इति युक्तः
तम आयु परमां गति यं प्राप्य न निर्वर्तन्ते तद्धाम परमं मम। पुरुषः स परः पार्थ भक्त्या लभ्यस्तु अनन्यया यस्य अन्तः स्थानि भूतानि येन सर्वम् इदं ततम्। यत्र काले तव आवृत्तिं चैव योगिनः प्रयात्व यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निज्योतिरः शुक्लः षण्मास उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। धूमो रात्रिस्तथा कृष्णः षण्मास दक्षिणायनं तत्र चान्द्रमसं ज्योति योगी प्राप्य निवर्तते। शुक्लकृष्णे गतिः एते जगतः शाश्वते मते एक्या यात्या अनावृत्तिम् अन्यया वर्तते पुनः। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भव अर्जुन। वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं प्रतिष्ठितम् अतीति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्ययम्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे तारक ब्रह्मयोगो नाम 8ष्टोऽध्यायः। 9म् अध्यायः राजगुह्ययोगः। श्रीभगवानुवाच इदं ते गुह्यं तं प्रवीक्ष्यामि अनुसूयवे ज्ञानं विज्ञानं सहितं यज्ज्ञात्वा मोक्षयसे अशुभात्। राजविद्या राजगुह्यं पवित्रमिदम् उत्तमम् प्रत्यक्ष आवगमं धर्म्यं सुसुखं कर्तुम् अव्ययम्। अश्रद्धाधानाः पुरुषा धर्मयस्य परन्तप अप्राप्य मां निर्वर्तन्ते मृत्युसंसारवर्त्मनि। मया ततम् इदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चान्यहं तेष्वस्थितः। न च मत्स्थानि भूतानि पश्य मे योगमेश्वरम् भूतभृन्न च भूतस्थितो ममात्मा भूतभावनः। यथा आकाशो स्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। सर्वभूतानि कौन्तेय प्रकृतं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पाद्यो विसृजाम्यहम्।
प्रकृतिं स्वाम् अविष्टाभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् आवशं प्रकृतिर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवद् आसीनाम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतूनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुष्यं तनुमाश्रितं परं भावम् अजानन्तो मम भूतमहेश्वरम् मोघ आशा मोघ कर्माणो मोघ ज्ञान विचेतसः राक्षसीम् आसुरीं चैव प्रकृतिमोहनीं श्रितः महात्मा मानस्तु मां पार्थ देवीं प्रकृतिमाश्रितः भजन्ति अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यततञ्च तद्व्रतः न मनस्यन्तश्च मां भक्त्या नित्ययुक्तौ उपासते ज्ञानयज्ञेन चापि अन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधाहम् अहम् औषधम् मन्त्रोऽहम् अहम् ऐवाज्यम् अहम् अग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओमकारा ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुरे प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम् तपामि अहम् वर्षं निगृह्णामि उत्सृज्यामि च अमृतान् चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविद्या मां सोमपः पूतपापयज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमाश्नोति दिव्यं देवी देवभोगा ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्थलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यास चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभुक्तानां योगक्षेमं वहाम्यहम् ये अपि अन्यदेवता भक्ता यजन्ति श्रद्धयान्वितः ते अपि माम एव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानन्ति तत्त्ववेनाथयश्च व्ययन्ति ते
यान्ति देवा व्रता देवा पितॄन् यान्ति पितृव्रतः भूतानि यान्ति भूतेज्यया यान्ति मद्याजिनो अभीमा पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदाहं भक्त्या उपाहृतम् अश्नामि प्रयत्यात्मनः यत् करोषु यदश्नासि यज्जुहोषु ददासि यत् तपस्यासि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभाफलैरेवं मोक्षयस्य कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तमामुपयशयसि समोऽहं सर्वभूतेषु न मे द्वेषी अस्ति न प्रियः ये भजन्तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेषु दुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छन्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थो व्यपाश्रित्य ये अपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रस्ते अपि यान्ति परमागतिम् किं पुनर्ब्राह्मणाः पुण्या भक्तराजर्षया तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एव श्रेयसि युक्त एवम् आत्मानं मत्परायणः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजगुह्ययोगो नाम नवमोऽध्यायः दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं नाम हर्षया अहमादिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजम् अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसमोहा क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपो दानं यशो अयशः भवन्ति भावभूतानां मत्ता एव पृथग्विधा महर्षयः सप्त पूर्वे
चत्वारो मनवस्तथा मद्भावमानसा जाता येषां लोक इमा प्रजः एतां विभूतियोगंश्च मम यो वेति तत्त्वतः सो अविकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य हि प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धा भावसमन्वितः। मच्चित्ता मतगतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते। तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्थो ज्ञानदीपनभास्वता। अर्जुनोवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभु आहुस्त्वं ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वाम् एतादृतिं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देव न दानवः। स्वयम् एवात्मनात्मानं वेत्तथा त्वं पुरुषोत्तमं भूतभावन् भूतेश देवदेव जगत्पते। वक्तुम् अर्हसि अशेषेण दिव्या हि आत्मविभूतया याभिर्विभूतिभिर्लोकान् इमां त्वां व्याप्य तिष्ठसि। कथं विद्याम् अहं योगीस्त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयसि भगवन्मया। विस्तारेणात्मनो योगं विभूति च जनार्दन भूयः कथया तृप्तिः शृण्वतो नास्ति मे अमृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या हि आत्मविभूतया प्रधानयन्तः कुरु श्रेष्ठा नास्ति अन्तो विस्तरस्य मे। अहम् आत्मा गुडाकेश सर्वभूतेशया स्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च। आदित्यनाम् अहं विष्णु ज्योतिषां रविरमुषमा मरीचिमारुतमस्मि नक्षत्रनाम् अहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि
भूतानामस्मि चेतना रुद्रनाम शङ्करश्चास्मि वित्तेषु यक्षरक्षसा वसुना पावकश्चास्मि मेरुः शिखरिणामहम् पुरोधसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पति सेनानीनामहं स्कन्दः सरसामस्मि साग्रः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपोऽस्मि स्थावराणां हिमालया अश्वत्थः सर्ववृक्षाणां देवऋषीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसममश्वानां विधि माम् अमृतो भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनामस्मि कामधु प्रजानय चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालकलयातामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनापवतामस्मि रामः शस्त्रभृतामहम् झजानामग्र चास्मि स्तोत्रसामस्मि जानवी सर्गाणामादिरन्तश्च मध्याह्न चैवाहम् अर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदातामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयकालो धाताहं विश्वतो मुखः मृत्युसर्वहरश्चाहम् उद्भावः च भविष्यताम् कीर्तिः श्रीवार्क च नारीणां स्मृतिर्मेधा धृतिः शमः बृहत्साम तथा सामना गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं छलयतयमस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनाम् अपि अहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि
नीतिरस्मि जिगीषता मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यत् स्यान्मया भूतं चराचरम् नान्यतोऽस्ति मम दिव्यानां विभूतीनां परन्तप ईशा तु देशतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवागच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवर्जुन विष्टभया हि मिदं कृष्णम् एकांशेन स्थितो जगत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः। 11 विश्वरूपदर्शनयोग। अर्जुनोवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्चितं यत्त्वया उक्तं वचस्तेन मोह्यं विगतो मम। भवापययो हि भूतानां श्रुतो विस्तरशयो मया त्वत्तः कमलपत्राक्ष महात्म्यमपि चाव्ययम्। एवमेतद्यथात्वम् आत्मनं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मनमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहूनि अदृष्टपूर्वाणि पश्याश्चर्याणि भारत। इहेकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अन्येन स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम्
अनेकदिव्याभरणं दिव्यानेकोदयातुयधम् दिव्यमालम्बरं दिव्यगन्धनुलेपनं सर्वाश्चर्यमयं देवम् अनन्तविश्वतोमुखम् दिव्य सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि वाः सदृशी सा स्याद् भासतस्य महात्मना तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमधनञ्जया प्रणमया शिरसा देवं कृताञ्जलिर्भाषत अर्जुनोवाच पश्यामि देवं तव देवदेहे सर्वां तथा भूतविशेषसङ्गान् ब्राह्मणामीशं कमलासनं स्थितं ऋषिं च सर्वमुर्गांश्च दिव्यान् अनेकबाहुदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्यतं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप कीर्तीनां गदीनां चक्रीणां च तेजोराशिं सर्वत्र दीप्तिमन्तम् पश्यामि त्वं दुर्निरीक्ष्यं समन्ता दीप्तनालार्कद्युतिमप्रमेयम् त्वम् अक्षरं परमं वेत्ति वेत्तयं त्वम् अस्य विश्वस्य परमं निधानम् त्वम् अव्यया शाश्वतधर्मगोप्ता सनातस्त्वं पुरुषो मतो मे अनादिमध्यन्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तिहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्वाया पृथयोरिदम् अन्तरं हि व्याप्तं त्वा एकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमिदं तवोग्रं लोकत्रयं प्रव्यथितं महात्मना अमीहि त्वं सुरसङ्घा विशन्ति केचिद्भीतः प्राञ्जलयो गृह्णन्ति स्वस्ति हि उक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यो वसवो ये च साध्या विश्वयाश्विनौ मारुतश्चोष्मापश्च गन्धर्वयक्षसुरसिद्धसङ्घाः वीक्षयन्ते त्वां विश्वमाताश्चैव सर्वे रूपं महत्ते बाहुवक्त्रनेत्रं महाबाहु बहुबाहुरूपादं बहूदरं बहूदंष्ट्रकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नाभः स्पर्शं दीप्तानेकवर्णं व्याततननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रव्यथितिनान्तरात्मा धृतिं न विन्दामि शमनश्च विष्णु
दंष्ट्रयकरलानि चाते मुखानि दृष्ट्वा एव कलानलसन्निभानि दिशो न जेने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वं धृतराष्ट्रस्य पुत्रः सर्वे सहैवानि पालसङ्गहे भीष्मो द्रोणः सूत्रपुत्रस्तथासो सहसा मदीयैरपि योद्धमुख्ये वक्त्राणि ते तवर्मान् विशन्ति दंष्ट्रैकरलानि भयानकानि केचिद्विलग्नदशनन्तरेषु सदर्शयन्ते चूर्णातेरुताम अङ्गे यथा नदीनां बहुवेगः समुद्रम् एवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राणि अभिविज्वलयन्ति यथा प्रदीप्तं ज्वलनं पतङ्गः विशन्ति नाशाय समृद्धवेगः तथैव नाशाय विशन्ति लोकस्तवापि वक्त्राणि समृद्धवेगः लेलीयस्य ग्रसमानः समन्ताल् लोकान् समग्रन् वदनेर्ज्वलाधिभिः तेजोभिरपूर्य जगत्समग्रं भाषास्तवोग्रः प्रतपन्ति विष्णु आख्याहि मे को भवानुग्रहरूपो नमस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नाहि प्रजानामि तव प्रवृत्ति श्रीभगवानुवाचः कालोऽस्मि लोकक्षयकृतप्रवृद्धो लोकान् समाहर्तुम् इह प्रवर्तः ऋतेऽपि त्वं न भविष्यन्ति सर्वे यो अवस्थिता प्रत्यनीकेषु योधः तस्मात् त्वम् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्षस्व राज्यं समृद्धम् माया एव तनिहतः पूर्वम् एव निमित्तमात्रं भव सव्यसाचिन् द्रोणंश्च भीष्मंश्च जयद्रथंश्च कर्णं तथान्यम् अपि योद्धावीरान् मया हतांस्त्वं जहिमा व्यथिष्टा युध्यस्व चेतासि रणे सपत्नात् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतः प्रणम्य अर्जुनोवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहर्षयति अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः कस्माच्च तेन नमेरन महात्मा गर्यसि ब्रह्मणोऽपि आदिकृत्रे अनन्तदेवेषु जगन्निवास त्वम् अक्षरं सद् असत् तत्परं यः त्वमादिदेवः पुरुषः पुराणस्तवमस्य विश्वस्य परं निधानम् वेदासि वेद्यं च परं च धाम त्वयि ततं विश्वमनन्तरूप वायुर्यमो अग्निवरुणः शशङ्खः प्रजापतिस्त्वं प्रपितामहश्च
नमो नमस्ते वस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तात् त्वत्पृष्ठतस्ते नमस्ते ते सर्वत्र एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा परवशं तदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादत् प्रमनेन वापि। यच्चावहासार्थम् असत्कृतोऽसि विहारशय आसनभोजनेषु एको अथवापि अच्युत तत्समक्षं तत्क्षाम्ये त्वम् अहम् अप्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुगरीयया न त्वत्समोऽस्ति अभ्यादिकः कुतोऽन्यो लोकत्रयोऽपि अप्रतिम प्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसाद्य त्वम् अहम् ईशम् ईड्यम् पितेव पुत्रस्य सुखेव सख्युः प्रियः प्रियाय हरसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दृश्य देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहु भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्। न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रहे एवं रूपः शक्य अहं निर्लोके दृष्टुं त्वदन्येन कुरु प्रवीर। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमित्रममेदम् व्यपेतभिप्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इते अर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयम् आश भूयः आश्वासयाम् आश चाभीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुनोवाच दृष्टवेदमनुष्यं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शम् इदं रूपं दृष्टवान् असि जन्ममम् देव अपि यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा
न दानेन न चेज्जया शक्य एवं द्रष्टुं दृष्टवानसि यन्मम। भक्त्वा तव अनन्यशक्या अहम् एवं विधो अर्जुन ज्ञातुं दृष्टुं च तत्त्वेन परवेष्टुं च परन्तप। मत्कर्म कृन् मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैर सर्वभूतेषु यः सममामेति पाण्डव। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। द्वादशाध्यायः भक्तियोगः। अर्जुनोवाच एवं सततयुक्ता ये भक्तस्त्वां पर्युपासते ये चापि अक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः। ये तवक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम अचिन्तयन् च कुटस्थम् अचलं ध्रुवम् समनिमेन्द्रिये ग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकारतस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहावधिर्व्यवापयते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अन्यन्य एव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि नाचिरत् पार्थ मय्या आवेशितचेतसाम्। मयि एव मन आधस्त्वा मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथा चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासे अपि असमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वं सिद्धिम् अवाप्स्यसि। अथैतदपि असक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलं त्यागं ततः कुरु यात्मवान्। श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां
मैत्रः करुण एव च निर्ममो निहङ्कारः समदुःखसुखशमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चया मयि अर्पितो मनो बुद्धि यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजेते लोको लोकान्नो द्विजते च या हर्षमर्षभयोद्वेगो मुक्त यः सा च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हर्षति न द्वेषति न शोचति न काङ्क्षति शुभाशुभः परित्यागी भक्तिमान् यः स मे प्रियः समाशस्त्रौ च मित्रे च तथा मान अपमानयो शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमति भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाधानमत्परमा भक्तस्ताते अतीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 अध्यायः।